ओम नमो नमः। नमो नमः महोदय। नमो नमः नमो नमः गुरुमा। नमो नमः। नमो नमः। अस्तु संकल्पपाठं करोतु। नमो नमः गुरुमा। नमो नमः। मैम नमो मैं नमः करूंगी गुरुमा। संकल्प मंत्र है। नमो नमः। संकल्प पाठ मैं करूंगी। अस्तु अस्तु भवती करोतु। नमो नमः महोदय। नमो नमः। पठा पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं त्यजाम्यहम् संस्कृते च सदा भक्तिः वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवः संस्कृतस्य कृते मनः आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। नमो नमः गुरुमा। नमो नमः। भूरिशो धन्यवादः। अद्यतनीयकक्षायां भवतां सर्वेषां हार्दिकं स्वागतम् अस्ति। इदानीं कक्षायाः प्रारम्भः भवति। अस्तु, गतदिवसे वयं किं किं पठितवन्तः वदन्ति वा? अव्ययपदम् पदम् शोभनं, धन्यवादः। आम्, उच्चैः शनैः इति आसीत्। पुनश्च शीघ्रं मन्दम् एतदपि आसीत्। अनन्तरं किम् आसीत्? अनन्तरं पुरतः पृष्ठतः वामतः दक्षिणतः उपरि अधः दिक्निर्देशनम्। दिक् निर्देशनम् इति अपि आसीत्। तर्हि वयं ज्ञातवन्तः किं किं दिक् निर्देशनं पुनश्च अव्ययपदानां प्रयोगं वयं पठितवन्तः। अस्तु, धन्यवादः। तो अद्य अस्माकम् अपरः एकः भिन्नः विषयः वर्तते। कः सः विषयः वयम् इदानीं पश्यामः। अत्र पश्यन्तु, पटलं दृश्यते वा? आम् महोदय। आं महोदय। अस्तु, तो अत्र गृहम् अस्ति। गृहम् अस्ति। एकः बालकः अस्ति अथवा छात्रः अस्ति। तो छात्रः गृहतः विद्यालयं गच्छति। अत्र गृहतः विद्यालयं गच्छति। प्रश्नः भवति, छात्रः कुतः विद्यालयं गच्छति? छात्रः कुतः विद्यालयं गच्छति? तो उत्तरमस्ति छात्रः गृहतः विद्यालयं गच्छति। पुनश्च छात्रः विद्यालयतः संगणककक्षां गच्छति। छात्रः विद्यालयतः संगणककक्षां गच्छति। छात्रः कुतः संगणककक्षां गच्छति? विद्यालयतः। पूर्णं वाक्यं पूर्णं वाक्यं वदन्तु। छात्रः वदन्तु। विद्यालयतः सङ्गणकं गच्छति। संगणककक्षां गच्छति। छात्रः विद्यालयतः संगणककक्षां गच्छति इति भवति। अस्तु, पुनश्च अस्ति छात्रः संगणककक्षातः। संगणक, अत्र संगणककक्षा अस्ति। तो संगणककक्षातः
उद्यानं गच्छति। छात्रः सङ्गणककक्षातः उद्यानं गच्छति। छात्रः कुतः उद्यानं गच्छति? छात्रः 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 सङ्गणक कक्षातः कक्षातः उद्यानं गच्छति। आम्। छात्रः उद्यानतः मन्दिरं गच्छति। छात्रः उद्यानतः मन्दिरं गच्छति। छात्रः कुतः मन्दिरं गच्छति? छात्रः उद्यानं छात्रः उद्यानतः मन्दिरं गच्छति। आम्, शोभनम्, धन्यवादः। छात्रः मन्दिरतः गृहम् आगच्छति। छात्रः मन्दिरतः गृहम् आगच्छति। तो छात्रः कुतः गृहम् आगच्छति? छात्रः छात्रः मन्दिरम् आगच्छति। सुन्दरं, शोभनं, धन्यवादः। तो इदानीं प्रश्नः भवति कुतः? कुतः इति प्रश्नः वर्तते। अस्माकं प्रश्नः अधुना प्रश्नकौशलं वयं पठामः तु अत्र कुतः इति प्रश्नः। कुतः कुतः इति प्रश्नः। तो अत्र पश्यन्तु, छात्रः गृहतः विद्यालयं गच्छति। छात्रः गृहतः विद्यालयं गच्छति। अधुना प्रश्नः भवति चेत् प्रश्नः भवति चेत् छात्रः कुतः विद्यालयं गच्छति? एवं प्रश्नः भवति। पुनश्च छात्रः विद्यालयतः सङ्गणककक्षां गच्छति। सङ्गणककक्षां गच्छति। तो प्रश्नः कथं भवति? वदन्तु। छात्रः कुतः सङ्गणककक्षां गच्छति। कुतः सङ्गणककक्षां गच्छति। सङ्गणककक्षां गच्छति इति प्रश्नः। पुनश्च छात्रः सङ्गणककक्षातः सङ्गणककक्षातः कुत्र गच्छति? उद्यानं गच्छति। तो प्रश्नः किं भवति? छात्रः कुतः उद्यानं गच्छति। उद्यानं गच्छति इति प्रश्नः। पुनश्च छात्रः उद्यानतः मन्दिरं गच्छति। अधुना प्रश्नः, छात्रः कुतः मन्दिरं गच्छति। सुन्दरं, मन्दिरं गच्छति। अत्र पुनरपि किं वर्तते? यत् छात्रः
छात्रः स्थानं न भविष्यति भवतु नाम एतावत् पर्यन्तं वयं वाक्यरचनां कुर्मः। छात्रः गृहतः विद्यालयं गच्छति। छात्रः कुतः विद्यालयं गच्छति। पुनश्च छात्रः विद्यालयतः सङ्गणककक्षां गच्छति। छात्रः कुतः सङ्गणककक्षां गच्छति। छात्रः सङ्गणककक्षातः उद्यानं गच्छति। छात्रः कुतः उद्यानं गच्छति। छात्रः उद्यानतः मन्दिरं गच्छति। छात्रः कुतः मन्दिरं गच्छति। तो एवं प्रकारेण किं भवति, अस्माकम् अत्र प्रयोगः भवति कुतः। कुतः एतस्य अर्थः कहाँ से। ओडिया भाषायां किं भवति? कहाँ से? केउठारु हाँ, केउठारु। अस्तु, धन्यवादः। तो कुतः कहाँ से, छात्रः गृहतः। पठन्तु भवन्तः इदानीं दृष्ट्वा पठन्तु। पठन्तु। हाँ, देखकर पढ़ना है, जो लिखा हुआ है वही पढ़ना है। कुतः विद्यालयं गच्छति। छात्रः गृहतः विद्यालयं गच्छति। छात्रः कुत्रः विद्यालयं गच्छति। छात्रः विद्यालयतः सङ्गणककक्षां गच्छति। छात्रः सङ्गणकं गच्छति। छात्रः सङ्गणककक्षां उद्यानं गच्छति। छात्रः उद्यानतः मन्दिरं गच्छति। मन्दिरं गच्छति। सुन्दरं, धन्यवादः। तो अत्र स्पष्टमस्ति अथवा समस्या अस्ति? अथवा समस्या अस्ति? स्पष्टमस्ति। अस्तु, भवतु नाम। तो एवं प्रकारेण कुतः द्वारा वयं पठितवन्तः च। अधुना गोपालः इति कश्चन बालकः अस्ति। तो गोपालः कुतः कुत्र गच्छति पश्यामः। गोपालः वाराणसीतः गच्छति। गोपालः वाराणसीतः प्रयागं गच्छति। गोपालः कुतः प्रयागं गच्छति? गोपालः वाराणसीतः। सुन्दरं। गोपालः प्रयागतः हरिद्वारं गच्छति। गोपालः कुतः हरिद्वारं गच्छति? गोपालः गोपालः हरिद्वारतः ऋषिकेशं गच्छति। गोपालः कुतः ऋषिकेशं गच्छति? गोपालः ऋषिकेशं गच्छति। गोपालः ऋषिकेशतः बद्रीनाथं गच्छति। गोपालः कुतः कुत्र गच्छति? गोपालः बद्रीनाथतः केदारनाथं गच्छति। गोपालः कुतः कुत्र गच्छति? गोपालः केदारनाथं गच्छति। गोपालः केदारनाथतः वृन्दावनं गच्छति। गोपालः कुतः कुत्र गच्छति? शोभनं। गोपालः वृन्दावनतः अयोध्यां गच्छति।
गोपालः कुतः कुत्र गच्छति? गोपालः गोपालः वृन्दावनतः वृन्दावनतः गच्छति। सुन्दरं। गोपालः अयोध्यातः वाराणसीम् आगच्छति। अयोध्यातः वाराणसीम् आगच्छति। पठतु। गोपालः अयोध्यातः वाराणसीम् गच्छति। शोभनं, धन्यवादः। धन्यवादः। तो एवं प्रकारेण तः द्वारा वयं किं कुर्मः? विच्छेदं कुर्मः यहाँ से। ठीक है। तो कई जगह ऐसा होता है कि हम लोग एक जगह से दूसरे जगह चले जाते हैं, तो पहले जो स्थान था वह हट जाता है। ठीक है ना। उसमें क्या होता है, हम जहां से हिंदी में बोलेंगे तो वहीं पर तह लगाना पड़ेगा। कुतः, कहां से। ठीक है। तो अभी यहाँ पर भी देखिए आप सब, दूसरा एक अभ्यास है। प्रयागतः आगच्छति। कुतः आगच्छति? प्रयागतः आगच्छति। गृहं गृहतः। विद्यालयः विद्यालयतः। पाकशाला पाकशालातः। वनं वनतः। नदी नदीतः। पाठशाला पाठशालातः। काशी काशीतः। पूरी पूरीतः। तो तह का अर्थ होता है से। अगर जयपुरी से हो हिंदी में तो संस्कृत में पूरीतः। काशी से काशीतः। पाठशाला से पाठशालातः। तो एवं प्रकारेण वयं जानीमः। इदानीम् अत्र पश्यन्तु, इतोपि उदाहरणानि सन्ति। मातुलः मथुरातः आगच्छति। मातुलः, अत्र पश्यन्तु, मातुलः मथुरातः आगच्छति। मातुलः कुतः आगच्छति? मातुलः मथुरातः आगच्छति। मथुरातः आगच्छति। अस्तु, शोभनम्। तो अत्र पश्यन्तु, वस्त्रं पेटिका स्वीकरोति। अगर कोई वस्त्र कहीं से लेना हो तो क्या करेंगे? तह लगा देंगे, है ना। और कुतः, वस्तुतः प्रश्न जब पूछेंगे तो कुतः लगाना है। तो वस्त्रं पेटिकातः स्वीकरोति। पेटिकातः स्वीकरोति। तो प्रश्नः भवति, वस्त्रं कुतः स्वीकरोति? कुतः? वस्त्रं पुष्पं वाटिकातः स्वीकरोति। प्रश्नः, स्वीकरोति। पुनश्च जलं द्रोणीतः आगच्छति। जलं द्रोणीतः आगच्छति। किं भवति? शोभनम्। तत्सर्वं भवन्तः ज्ञातवन्तः, तत्र समस्या नास्ति। अस्ति वा समस्या? नास्ति महोदय। अस्तु अस्तु, भवतु तर्हि। तो अत्र किञ्चित् पश्यन्तु। अत्र इतः, अत्र इसका क्या अर्थ है? यहाँ। और इतः का अर्थ है यहाँ से। यहाँ से, ठीक है। और तत्र का अर्थ है वहाँ, वहाँ। और ततः का अर्थ होता है वहाँ से, वहाँ से।
ततः वहां से हो जाएगा। तो अहम ततः कुत्र गच्छामि? अहम ततः मंदिरं गच्छामि। अहम अत्र अस्मि। अहम इतः कुत्र गच्छामि? अहम इतः तत्र गच्छामि इति भवति। स्पष्टमस्ति वा? आं महोदय। आं महोदय। हाँ, एतत् लिखन्तु भवन्तः एकवारं लिखन्तु एतत्। अत्र इतः कुत्र कुतः। पुनश्च मध्ये यानि वाक्यानि सन्ति तानि लिखन्तु। यदा लेखनं समाप्तं भवति तदा सूचयतु। लिखन्ति वा? आं गुरुमा। आं महोदय। लिखन्तु। मुखेन उच्चारणं कृत्वा एव लिखन्तु, तदा इतोपि सम्यक् भवति। अभवत्? आं गुरुमा। अस्तु, धन्यवादः। तो एकवारं पठन्तु सर्वे। अत्र अहम् अत्र अस्मि। अहम् अहम् अत्र अस्मि। अहम् इतः कुत्र गच्छामि इति प्रश्नः। अहम् इतः कुत्र गच्छामि? अहम् इतः तत्र गच्छामि। अहं ततः कुत्र गच्छामि? अहं ततः मन्दिरं गच्छामि। एवं प्रश्नः भवति। स्पष्टमस्ति? आं गुरुमा। अस्तु, तर्हि अधुना अग्रे सरामः। तत्र अस्ति विषयः बहिः अन्तः। बहिः अन्तः। तो अत्र पश्यतु, बहिः
वृत्तम अस्ति, मध्ये वृत्तम एकम अस्ति। ये दिख रहा है ना लाल रंग का, यह वृत्त है। तो अभी यहाँ पर बोला गया है बहिः शब्द का प्रयोग करना है और अंतः शब्द का प्रयोग करना है। तो वृत्तस्य बहिः महिलाः सन्ति। वृत्तस्य बहिः महिलाः सन्ति। वृत्तस्य अन्तः पुरुषाः सन्ति। वृत्तस्य अन्तः पुरुषाः, अथवा अत्र पश्यन्तु महिलाः एव सन्ति इति भवति। अस्तु, तो अन्तः बहिः शब्दद्वयमस्ति। अधुना शब्दद्वयं वर्तते, तो लिखित्वा स्थापयन्तु। एकं तु अस्ति अन्तः, द्वितीयमस्ति बहिः। बहिः अन्तः। वृत्तस्य बहिः महिलाः सन्ति। वृत्त के बाहर महिलाएं है। वृत्तस्य अन्तः महिलाः सन्ति। और किं भवति अत्र पश्यन्तु, अन्तः वृत्तस्य अन्तः। अत्र किं भवति? वृत्तस्य अन्तः। पुनश्च बहिः योगे पञ्चमी भवति। पञ्चमी विभक्तिः इत्यस्य प्रयोगः भवति। यथा वृत्तात् बहिः। वृत्तात् बहिः के सन्ति अथवा का सन्ति? काः सन्ति? महिलाः सन्ति। महिलाः सन्ति। शोभनं, महिलाः सन्ति। अस्तु, बहु सम्यक्। अधुना अत्र एकं गृहम् अस्ति, काल्पनिकं गृहं वर्तते। तत्र पश्यन्तु, तत्र पश्यन्तु गृहे, तो गृहे वस्तूनि सन्ति। तो अधुना अन्तः इत्यस्य पदस्य संयोजनं कृत्वा वयं वाक्यरचनां कुर्मः। यथा गृहस्य अन्तः दन्तकूर्चः अस्ति। गृहस्य अन्तः सन्दंशिका अस्ति। गृहस्य अन्तः उत्पीठिका अस्ति। गृहस्य अन्तः वाहनम् अस्ति। गृहस्य अन्तः स्थालिका अस्ति। गृहस्य अन्तः दूरदर्शनम् अस्ति। गृहस्य अन्तः यन्त्रम् अस्ति। गृहस्य अन्तः वस्त्रम् अस्ति। गृहस्य अन्तः दर्पणः अस्ति। तो एवं प्रकारेण वयं पठितवन्तः। अन्तः संयोजनेन वयं वाक्यरचनां कथं कुर्मः। अत्र पश्यन्तु बहिः, गृहात् बहिः, घर से बाहर। घर से बाहर। से को अच्छे से ध्यान में रखोगे तो क्या हो जाएगा, समझ में आ जाएगा। ठीक है, अंतः और बहिः इन दोनों का प्रयोग कब कब होगा वह आप लोगों को समझ में आ जाएगा। तो गृहात् बहिः, घर से बाहर। घर से, तो गृहात् बहिः पत्रिका अस्ति। गृहात् बहिः वृक्षः अस्ति। गृहात् बहिः कारयानम् अस्ति।
गृहात् बहिः विमानम् अस्ति। गृहात् बहिः मापिका अस्ति। गृहात् बहिः फेनकम् अस्ति। गृहात् बहिः कर्तरी अस्ति। गृहात् बहिः मार्गः अस्ति। तो अत्र बहिः तथा अन्तः पदद्वयस्य संयोजकत्वात् एव अस्माकं में अयं विषयः फलीभूतः जायते। अस्तु, तो यहाँ से ही हम लोगों को पता चलता है इसका क्या अर्थ निकल रहा है। ठीक है, इसमें कोई समस्या है क्या? कुत्रचित् समस्या अस्ति वा? समस्या नास्ति। अस्तु, भवतु नाम अधुना नास्ति महोदय। नास्ति। हाँ, अस्तु। एतस्य वाक्यरचनां कृत्वा वयं स्थापयामः। यावत् पर्यन्तं वाक्यरचनां न कुर्मः तावत् पर्यन्तं समस्या भवितुं शक्यते। समस्या भवितुं शक्यते। अस्तु, भवतु नाम बहिः बहिः पुनश्च अन्तः अन्तः पदद्वयं वर्तते। तो गृहात् बहिः गृहात् बहिः गृहात् बहिः पुनश्च गृहस्य अन्तः गृहस्य अन्तः एवं भवति। गृहात् बहिः गृहस्य अन्तः इति अस्ति। स्पष्टमस्ति? गृहात् बहिः वृक्षः अस्ति। वृक्षः वृक्षः अस्ति। गृहात् बहिः वृक्षः अस्ति। तथा गृहस्य अन्तः पत्रिका अस्ति इति। गृहात् बहिः वृक्षः अस्ति। गृहस्य अन्तः पत्रिका अस्ति। अच्छा, बहियोगे पंचमी इति सर्वदा स्मरणीयम्। बहिः योगे पंचमी विभक्ति। गृहात् बहिः घर से बाहर। गृहात् बहिः इति भवति। पुनश्च घर के अंदर तो गृहस्य अन्तः अस्ति। गृहस्य अन्तः पत्रिका अस्ति इति भवति। एकवारं पठन्तु, भवन्तः पठन्तु। पत्रिका अस्ति। बहु शोभनं। तो अन्तः बहिः द्वयं वर्तते। द्वयोः स्पष्टीकरणं जातम्। हाँ, अधुना अत्र पश्यन्तु। वृक्षः आम्रफलम्। वृक्षः आम्रफलम्। अत्र किं लिखितं वर्तते? क्या लिखा हुआ है बताओ? वृक्षात् वृक्षः वृक्षतः आम्रफलं स्वीकरोति। वृक्षः अस्ति, आम्रफलम् अस्ति, पुरुषः अस्ति। अतः पुरुषः
वृक्षतः आम्रफलं स्वीकरोति। पुरुषः वृक्षतः आम्रफलं स्वीकरोति। पुरुषः कुतः आम्रफलं स्वीकरोति? पुरुषः पुरुषः आम्रफलं स्वीकरोति। सुन्दरम्। अत्र जलप्रपातः पर्वततः भवति। जलप्रपातः कुतः भवति? जलप्रपात शोभनम्। अत्र धनं कुतः आनयति? धनं वित्तकोशतः। अत्र किं भवति? वित्तकोशः धनं वित्तकोशतः आनयति। तो तः संयोजकत्वात् तत्र पश्यन्तु बहूनि पदानि सन्ति। भवन्तः एकवारम् अभ्यासं कुर्वन्ति वा? अभ्यासं कुर्वन्ति वा? आं महोदय। तो शीघ्रं वदन्तु। वृक्षः वृक्षतः, ग्रामः ग्रामतः, वृक्षः वृक्षतः, ग्रामः ग्रामतः, आपणः आपणतः, देशः देशतः, हिमालयः हिमालयतः, विद्यालयः विद्यालयतः, कार्यालयः कार्यालयतः। अत्र पश्यन्तु। वनं वनं वनतः, मन्दिरं मन्दिरतः, उद्यानतः, वनं वनतः। सोपानतः। शोभनं, धन्यवादः। अत्र वाक्यरचना करणीया। फलं वृक्षतः किं भवति? फलं वृक्षतः भवति। तर्हि पतति। पतति। फलं कुतः पतति? पुस्तकं स्यूततः पतति। पुस्तकं कुतः पतति? जलं मेघतः पतति। जलं कुतः पतति? जलं मेघतः पतति। सुन्दरम्। आम्। पुनश्च किं भवति? दन्तः पतति। अन्तिमं आम्, सुन्दरं, शोभनं, धन्यवादः। अत्रापि उदाहरणानि सन्ति। बालकः गृहतः आगच्छति। बालकः कुतः आगच्छति इति प्रश्नः। बिडालः अवतरति। बिडालः अवतरति, तो बिडालः लोकयानतः अवतरति। बिडालः लोकयानतः अवतरति। बिडालः कुतः अवतरति? अस्तु, धन्यवादः। इतः परमस्ति। अत्र पश्यन्तु, पर्णं पर्णं जलं। तो जलं पर्णतः, पर्ण इत्युक्ते पत्ता, ठीक है। तो जलं पर्णतः पतति। जलं पर्णतः पतति। तो अत्र वाक्यरचना करणीया।
तत्र प्रश्नद्वारा प्रश्ननिर्माणं कुर्वन्तु। पर्णं जलं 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 कुतः पतति जलं पन्नतः जलं पन्नं पन्नतः पतति। हाँ, पन्नतः, पन्नमिति न भवति, पन्नतः जलं पन्नतः पतति, एवं प्रकारेण भवति। स्पष्टमस्ति वा? अत्र आकारान्त ईकारान्त एतद्द्वयमपि दत्तमस्ति। यथा लता लतातः, पाठशाला पाठशालातः, स्थालिका स्थालिकातः, द्विचक्रिका द्विचक्रिकातः, वाटिका वाटिकातः, पेटिका पेटिकातः, कपाटिका कपाटिकातः। तो एवं प्रकारेण वयं वदामः। नदी लतातः लता लतातः पाठशाला पाठशालातः सुन्दरं, शोभनं, धन्यवादः। कपाटिका कपाटिका कपाटिकातः। उत्तमं। तो एवं वयं पठितवन्तः बहूनि पदानि। अत्र माधवः अपि कश्चनः अस्ति। नपुंसकलिङ्गस्य अपि प्रयोगः भवति इति अस्ति। अस्तु, भवतु नाम। तो इदानीं पर्यन्तं वयं यद् पठितवन्तः तद् अत्र एतावत् पर्यन्तं सम्यक्तया प्रायशः भवन्तः अवगतवन्तः। हलो, म्यूट् कुर्वन्तु। अन्म्यूट् किमर्थं भो? म्यूट् कुर्वन्तु। अत्र अन्म्यूट् अस्ति, यस्मात् कारणात् किं भवति, तत्र वारं वारम् आगच्छति, वार्ता आगच्छति। तथा न करणीया। अस्तु, धन्यवादः। इदानीं वयं किं कुर्मः, इदानीम् एकं गीतं शृण्मः। ततः परं वयं यदि इतोपि समयः भवति तर्हि पठामः, न भवति चेत् अनन्तरं विरामं दद्मः। गतदिवसस्य भवन्तः सम्यक्तया अवगतवन्तः तु? पिछले कल का जो था वो सब आप लोगों को अच्छे से पता चला ना, कैसे होगा, क्या होगा? हाँ महोदय। सदैव याद रखना है, सदैव स्मरणे भवतु इति मम अनुरोधः। अत्र अहं पटलं दर्शयामि, पश्यन्तु। गीतगानमस्ति। सुन्दर सुरभाषा, मुनिवर विकसित कविवर विलसित मंजुल मंजूषा, सुंदर सुरभाषा, सुंदर सुरभाषा, मुनिवर विकसित कविवर विलसित मंजुल मंजूषा, सुंदर सुरभाषा, सुंदर सुरभाषा। अयि माता स्तव पोषण क्षमता, मम वचनातीता, सुंदर सुरभाषा, सुंदर सुरभाषा।
मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुर भाषा सुंदर सुर भाषा वेद व्यास वाल्मीकि मुनीनां कालिदास वाणादि कवीनां पौराणिक सामान्य जनानां जीवनस्य आशा सुंदर सुर भाषा सुंदर सुर भाषा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुर भाषा सुंदर सुर भाषा श्रुति सुख निनदे सकल प्रमोदे स्मृति हित वरदे सरस विनोदे गतिमति प्रेरक काव्य विशारदे तव संस्कृति रेशा सुंदर सुर भाषा सुंदर सुर भाषा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुर भाषा सुंदर सुर भाषा नवरस रुचिरालंकृति धारा वेद विषय वेदांत विचारा वेद्य व्योम शास्त्रादि विहारा विजयते धराया सुंदर सुर भाषा सुंदर सुर भाषा मुनिवर विकसित कविवर विलसित मंजुल मंजूषा सुंदर सुर भाषा सुंदर सुर भाषा सुंदर सुर भाषा गीतं कथम् अस्ति वस्तुतः गीतं सुन्दरम् अस्ति तस्य कारणं किं वर्तते संस्कृतं सुन्दरम् अस्ति सुन्दर सुरभाषा सुन्दर सुरभाषा आम् सुन्दर सुरभाषा अतः संस्कृतमस्ति आम् सुन्दरी भाषा एषा भाषा सुन्दरी भाषा अस्ति एषा भाषा संस्कृतमया भाषा अस्ति संस्कृतमयी भाषा अस्ति संस्कारमयी भाषा अस्ति एषा भाषा अस्माकं जननी अस्ति अतः वयं सर्वेपि संस्कृत भाषां पठामः वयं सर्वेपि संस्कृतस्य कृते जीवामः वयं सर्वेपि संस्कृतेन वार्तालापं कुर्मः इति अस्माकं प्रकृष्टतया एव किं भवितव्यम् उद्देश्यं भवितव्यम् अस्तु तो
एतावत् पर्यन्तम् अद्य अस्माकं पाठः आसीत्। वयमद्य किं किं पठितवन्तः पुनरेकवारं वदन्तु। किञ्चित् ते पुनरवलोकनं कुर्वन्तु। वयं यद् यद् पठितवन्तः किम् आसीत्? कुतः बहिः कुतः कुतः बहिः बहिः अन्तः अन्तः बहिः अन्तः। बहिः अन्तः। अस्तु। अन्तः अन्तः तो अन्तः योगे का विभक्तिः भवति? षष्ठीः पञ्चमी विभक्तिः। षष्ठीः षष्ठीः भवति। हाँ, अन्तः योगे गृहस्य अन्तः षष्ठी विभक्ति। गृहस्य अन्तः षष्ठी विभक्तिः भवति। पुनश्च बहिः योगे का विभक्तिः भवति? पंचमी विभक्ति। गृहात् बहिः। घर से स हिंदी भाषया अपि यदि वयं वाक्यरचनां कुर्मः तत्रापि से इत्यस्य प्रयोगः भवति। घर से बाहर पेड़ है, गृहात् बहिः वृक्षः अस्ति। घर से बाहर नदी है, तो गृहात् बहिः नदी अस्ति। घर से बाहर मार्ग है, रास्ता है, किं भवति? वदन्तु। मन्दिरम् अस्ति। घर से बाहर रास्ता है, मार्गः अस्ति। बहु शोभनं। गृहात् बहिः मार्गः अस्ति। गृहात् बहिः मार्गः अस्ति। अनुवादं करणीयमस्ति। अनुवादस्य कृते अहं पृच्छामि। घर से बाहर विद्यालय है, किं भवति? गृहात् गृहात् बहिः विद्यालयः अस्ति। बहिः, गृहात् बहिः विद्यालयः अस्ति। शोभनम्। अभी अन्तः योगे षष्ठी विभक्त्याः प्रयोगं वयं पश्यामः किञ्चित्। यथा गृहस्य अन्तः माता अस्ति। घर के अंदर माताजी है। गृहस्य अन्तः आसन्दः अस्ति। घर के अंदर आसन है। गृहस्य अन्तः पुस्तकम् अस्ति। घर के अंदर पुस्तक है। गृहस्य अन्तः जनाः सन्ति। घर के अंदर लोग है। तो एवं प्रकारेण वयं यदि वाक्यरचनां कुर्मः तदा बहु सुन्दरतया सुष्ठुतया भवन्तः अभ्यासमाध्यमेन पारङ्गताः भवितुं शक्नुवन्ति। तत्र संदिग्धता नास्ति एव। अतः सम्यक्तया पठन्तु, सम्यक्तया अभ्यासं च कुर्वन्तु। इतोपि यत् यत् अवगमनं न भवति तत् एकवारं पृच्छतु। मम वैयक्तिक दूरभाषासङ्ख्या द्वारा अपि भवन्तः प्रष्टुं शक्नुवन्ति। अस्तु, तो अत्र एकवारं मैं श्लोकमेकं मैं उक्त्वा वयम् अत्र समापयामः। मतयो यत्र गच्छन्ति तत् वयं पठितवन्तः वा? मतयो यत्र गच्छन्ति तत्र गच्छन्ति वानराः इति न पठितवन्तः। अद्य किञ्चित् अभ्यासं कुर्मः। श्वः एतस्य उपरि वयं पठामः किञ्चित्। मतयो यत्र गच्छन्ति तत्र गच्छन्ति वानराः। शास्त्राणि यत्र गच्छन्ति तत्र गच्छन्ति वैनराः। मतयो यत्र गच्छन्ति तत्र गच्छन्ति वानराः। शास्त्राणि यत्र गच्छन्ति तत्र गच्छन्ति वैनराः।
मतयो यत्र गच्छन्ति तत्र गच्छन्ति वानराः शास्त्राणि यत्र गच्छन्ति तत्र गच्छन्ति वैनराः। अस्तु, मतयो यत्र गच्छन्ति तत्र गच्छन्ति वानराः शास्त्राणि यत्र गच्छन्ति तत्र गच्छन्ति वैनराः। श्वः एतस्य उपरि वयं किञ्चित् व्याख्यां कुर्मः, शृण्मः च। अस्तु, अद्य अत्रैव वयं समापयामः। पुनरपि श्वः मेलिष्यामः।